श्रीगुरुभ्यो नमः। हरिः ॐ। हरिः ॐ। मा वासोः पावित्रामास्द्यौरासि पृथिव्यासि मातारिष्वानो घर्मोऽसि विश्वाधा आसि परमेणाधाम्ना दृग्हस्वामाह्वार्मात् जज्ञापादर्वारेखीता वासोः पावित्रामासि शतधारं वासोः पावित्रामासि सहस्राधारं मा देवस्त्वा सविता पुनाद्वासोः पावित्रेण शतधारेण सुपुवाकामाधुक्षः सा विश्वायुः सा विश्वकर्मा सा विश्वाधायाः इन्द्रस्य त्वा भागं सोमे नाता न च मे विष्णो हव्यं रक्षा।